राजे प्रतिष्ठान पुणे सविनयम प्रस्तुयते आकारः वक्रतुंड तिष्ठ आगच्छात्र सपदि एव द्विदिनं पश्यामि अहं प्रभाते अध्ययन समये तव लोपः रात्रौ निगलन समये तावत् उदयः को पूरयति तव अध्ययन शेषः तो पिताश्री उताहो पितामहः उपविशात्र गृहाण एतत् पुस्तकम् उद्घाटय कुत्रास्ति पायथागोरस सिद्धान्तः किं वदति सः न जाने तात शृणु तर्हि आधारवर्गेन उच्छ्राय वर्गः मेलितः कर्णवर्गेन समान संख्या प्राप्यते बुध्यसि वा न जाने तात रे वक्रतुंड अवधानं देहि अयम् आधारः एषः उच्छ्रायः अयं च कर्णः गच्छति वा मस्तके रे वद आमिति वा न इति न जाने सावधानं देहि किमस्ति पायथागोरस सिद्धान्तः कर्णवर्ग नाम आधारवर्ग उच्छ्रायवर्गयोः युति समान संख्या ज्ञायते वा अधुना रे मूर्ख उत्तरं देहि श्रीमुखेन न किमपि शक्नोमि ज्ञातुं यत् भवान् वदतु तर्हि कथं स्पष्टं यद् अद्यावधि पाठितं यत् पठितम् अद्यावधि अवलेशमपि तस्मात् न कथितं किं कथयसि अप्पा विषय उत्तीर्णः न भवति तावत्पर्यन्तं न कोऽपि तेन सह संवदिष्यति अप्पा न कलयति बिट्टू पश्चात उच्छम वहति विपुलम तच्च धुनो त्यज्रम
दीर्घग्रीवः स भवति खुरस्तस्य चत्वार एव षष्पाण्यत्ति प्रकिरति शकृत्पिण्डकान् आम्रमात्रान् किं व्याख्यानैर्व्रजति स पुनर्दूरमेहेहि यामः। अयं श्लोकः किं वर्णयति? एतद् वर्णनं भवति अश्वस्य। अश्वस्य? आम्। तस्य वर्णनं न कदा श्रुतपूर्वम्। एतत् वैशिष्ट्यं वर्तते। एकं नाटकं वर्तते रामायणविषयकं। त्वं जानासि यद् रामस्य अश्वमेधसमये तेन एकः अश्वः सृष्टः आसीत्। अपि च यदा सः वाल्मीकिमुनेः आश्रमं प्राप्त तस्य पुत्राभ्यां सः अवरुद्धः। तर्हि कोऽस्य वर्णनस्य विशेषः? तौ तु जन्मनः प्रभृति आश्रमे एव आस्ता मुनिकुमारकैः सह। तेषु केनापि न कदापि अश्वः दृष्टः आसीत्। तेषां सर्वेषां कृते अश्वस्य प्रत्यक्षदर्शनम् आश्चर्यकरमिव। ते बटवः तत्र आगत्य लवकुमाराय अश्वं वर्णयन्ति, अपि च वदन्ति सः अश्वः दूरं यास्यति, तत्पूर्वं तत्र गत्वा प्रत्यक्षीकुरु त्वमपि। अश्वस्य वर्णनं तु तैः यथावत् कृतम्। एतद् वर्णनं नाट्यकारेण चित्रितं वर्तते। रामस्य पुत्रौ तस्य अज्ञातौ तयोरपि पिता परकीय इव। भाग्यस्य नाट्यमेव अत्र चित्रितं वर्तते। बिट्टु, भाग्यं विना न कस्यापि उत्कर्षः भवति, नापि राजकुमाराणां। यद् दैवेन घटितं तदेव भविष्यति। तत्र न कोऽपि महान् वा कनिष्ठः वा। देवरूपी राम अपि भाग्यं पारयितुं न समर्थः आसीत्। ज्ञातं वा? आम्। बिट्टु, श्वः यदा अध्ययनार्थम् आगमिष्यसि तदा सर्वाणि गणितानि यथाविधि कृत्वा आगच्छ। मया पाठितया एव रीत्या। तात यथा गणितं तथा अन्यानपि विषयान् कस्मात् न पाठयति भवान्? न गणितविषयमेव मम पाठनविषयः। अन्ये तु सर्वे मायी युष्मान् पाठयिष्यति। भाषाविषये मत्तसा निपुणा। परम् एतत् पद्यं तावत् भवता सुष्ठुरीत्या पाठितं। सत्यम्। आम्। परम् अहं गणितमेव पाठयिष्यामि। अतः परम् अद्य मयि शालां गतास्ति, किमपि कार्यविशेषं वर्तते, अतः मया शिक्षितम्। अधुना अतः परं गणितम् एव पाठयामि। अन्यान् सर्वान् विषयान् तु मायी। अधुना गच्छ, शालागमनवेला जाता। झटिति सिद्धो भूत्वा शालार्थं प्रतिष्ठस्व। गच्छ। बिट्टु, श्वः सर्वाणि गणितानि यथाविधि कृत्वा आगच्छ। मया पाठितया एव रीत्या। आमप्पा। किं परिणामः आगतः? उत्तीर्णः ननु वक्रतुण्ड? किं न वक्रतुण्ड आगच्छ छात्र। वद, किमस्ति पायथागोरसः सिद्धान्तः? न जाने। आधारवर्गेन उच्छ्रायवर्गः मेलितः कर्णवर्गेन समानसंख्या प्राप्यते। आधारवर्गेन उच्छ्रायवर्गः मेलितः कर्णवर्गेन समानसंख्या प्राप्यते। वर्तुलस्य परिधि नाम द्विर्पाय गुणिता त्रिज्या। वर्तुलस्य परिधि नाम द्विर्पाय गुणिता त्रिज्या। वर्तुलस्य परिधि नाम
घनकारस्य घतः भुजस्य घन घनकारस्य घतः भुजस्य घन घनकारस्य घट एकम अधिकम एकम द्वे भवति एकम अधिकम एकम द्वे भवति एकम अधिकम एकम द्वे भवति आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते आधार वर्गेण उभय वर्ग मिलितः कर्ण वर्गेण समानसंख्या प्राप्यते काम कथयामि कथं सिंहमूषकयोः आसीद्वनान्तरे कः अपि सिंहः स एकाया गवरायां निवसति स्म। मायि एतां सिंहमूषककथायाः अन्यां कामपि कथयामि यदि नाम आसीदेकः बालः तस्य कथा तस्य किमपि नाम स्यात् ननु? आवश्यकं किं नाम आं स्यातेव। तर्हि किं दास्यामि तं नाम बिट्टुतः ब तर्हि क इत्यपि योजयामः वक्रतुण्ड आगच्छ तर्हि मयि कथा एषाम् अबकस्य अयमस्माकम् अबक कस्यामपि परीक्षाम् अनुत्तीर्णो भवति तदा तस्य तात तस्मै अतीव क्रुध्यति कदाचन तु भोजनपि न यच्छति तस्मै न कहापि गृहे तेन सह भाषते निजं किमपि वस्तु न दातव्या तस्मै। इयं कथा तु वक्रतुण्ड आर्यस्य ननु? वक्रतुण्ड अतः परां कथां श्रोतुं न इच्छसि किम्? जानामि अवशिष्टां कथां। तर्हि कः अन्तः अस्याः कथायाः? कः अन्तः स्यात्? पुनः वक्रतुण्ड अनित्तूर्णः भवेत् वा? न जाने परं प्रयतामहे। वयं किं प्रयतामहे? आर्यस्य गणितं तु वयं न जानीमः। यदि ज्ञायते चेत् नाम किं? वक्रतुण्ड दादा यत् करोति गणितं तद् यदि वयम् अद्य एवं कर्तुं शक्नुमः तर्हि? नाम साम्प्रतमेव अहं कर्तुं पारयामि। अपि अहमपि पश्य वक्रतुण्ड क्षवर्गः 25 मूल्यकः तर्हि क्षः 5 मूलकः
सरलम समीकरणम. माई शृणु ननु सत्यम न आकलितुम पारयामि यत्त्वं पाठयसि. अवहितो भव पूर्णतया लीलया नात्ससि. न आकलयामि एवं करोमि. इदं गणितं मुखोद्गतम् एव करोमि. रे वक्रतुंड. कथं तर्हि कस्य अध्ययनं चलति? मया सह मा वद. तथा भवतु, मात्रा सह वदामि. कथय माई? वर्ग समीकरणानि अयं च वदति गणितं मुखोद्गतं करोमि इति. रे वक्रतुंड. न माई, गणितानि एव न कण्ठस्थानि कार्याणि, तानि स्पष्टीकर्तव्यानि, स्वरूपं तेषां व्याकर्तव्यं, तेन तादृशानि इतराणि कर्तुं सुशकम्. मद्वचनं कुरु. अप्पा यावत् गृहे न वर्तते तावत् मया सह सम्भाषस्व. वद, कं पाठं पठसि? वर्ग समीकरणानि. तदर्थं किं करणीयम् अस्माभिः? तदर्थं संख्यावर्गः ज्ञेयः. कथय तावत्. किं नाम संख्यावर्गः? संख्यावर्गः नाम तया एव संख्यया तां गुणनं. प्रस्तुतं गणितवयं पश्य. क्ष इत्यस्य वर्गः 25. अधुना 5 इति संख्यां 5 एव गुणनं कुर्मः. 25. तर्हि पञ्चवर्गः 25. अपि च तस्य वर्गमूलं 5. 4 चतुर्भिः गुणिता कति स्युः? 16. नाम चतुर्वर्गः 16. अपि च 16 इति अस्य वर्गमूलं चतुसंख्या. त्रिगुणिता त्रेण 9. अपि च 9 इति अस्य वर्गमूलं 3. द्विगुणितः द्विसंख्या 4. द्विसंख्यायाः वर्गः 4. चतुस्संख्यायाः 2. माई अथ कथय. एकेन गुणितः एकः कति? 1 एव. एकः वर्गः 1. अपि च एकस्य वर्गमूलं 1. प्रथमः कल्पः. साधु साधु. बिट्टू त्वं केवलं श्लेषलेपं कुरु. श्लेषनं कर्तुं न पारयसि. पश्य कथां बद्धा एषा पताका वक्रीभूता ननु. सरलमेव कर्तितं मया. स्थिरीभूय श्लेषलेपम् अर्पय, तर्हि झटिति श्लिष्टा भविष्यन्ति. अधुना मुखलेपं कुर्य, कार्ये लग्नः भवत. रे वक्रतुंड. ताई, मातेन सह वद. कस्मात्? गृहे न कः अपि तेन संवदते. तातैः नियमः कृतः. यत् यस्तेन वक्रतुण्डार्येण सह भाष्येत सः दण्डार्हः. को दण्डः स्यात् मदर्थम्? अद्य रात्रौ भोजनं न प्राप्स्यसि. मान्यः एषः दण्डः मम. ताई, कस्मात् मया सह संभाषसे? मत्कारणात् मास्तु तव पीडा. अन्यपीडायाः कृते एवं चिन्ता तव? परं किम् आत्मपीडायाः? मया तु सोढव्या एव सा. यतः एक एव ननु गणिते अनुत्तीर्णः. न केवलं भूतः, अद्यापि एव अनुत्तीर्णः. किमेषः मम महान् प्रमादः? कदापि नास्ति. परं द्विवारम् अनुत्तीर्णो भूत्वा यदि तृतीयसमये उत्तीर्णो भवसि तर्हि तव हानिः स्यात् वा? न हानिः वा न लाभः. गणितं ज्ञातम् अशक्यमेव. तर्हि न कथमपि प्रयतितव्यम्. कस्मात् न? नैके यत्नाः उपाया च कृताः. अन्येन शिक्षकेन सह पाठयिष्यामि इत्युक्तम्.
मित्रैः मिलित्वा अध्ययनं करोमि अपि इति उक्तम्। यतः एक एव कथनं स एव मां पाठयिष्यति। माम आकलितुं ज्ञातुं वा तथा तस्य इच्छा एव नास्ति। अरे वयमपि तस्य सविधे पठितं गणितविषये। समग्र ग्रामे न कः अपि तातेन तुल्यः तातसमः वा गणितविषये। किं न जानामि अहं, परं सः यत् पाठयति तस्य आकलनमेव न भवति। आरम्भ तु तस्य पुरतः मूढैव तूष्णीं तिष्ठामि स्म। यावत् ते न ज्ञातं तावत् समीचीनं वा आसीत्। परं यदा सः ज्ञातवान् तदा किमपि अविचार्यैव केवलम् आरब्धं तेन। श्लेषयेताम्। किम् आकारः एषः? त्रिकोणाकार। किं रूपः त्रिकोण? लम्बत्रिकोणः। अस्य आधारः, एष च लम्बः। कः पायथागोरसस्य सिद्धान्तः? न जाने। कर्णवर्गः आधारवर्गः उच्छ्रायवर्गयोः योगः समानः। एतर्हि यदि आधारः 3 सेण्टिमीटर् उच्छ्राय 4 तर्हि कति मितिः स्यात् कर्णः? त्रिवर्गः कति? 9 चतुःसङ्ख्यायाः 16 द्वयोः मेलनं 25। कस्य वर्गः 25? पञ्चसङ्ख्यायाः वर्गः 25। तर्हि कर्णस्य परिमाणं 5। साधितं ननु? श्लेषय अधुना पताकाम्। बिट्टू सरलमेव सरळमेव पठितुं वक्रीभूतं ननु। त्वं केवलं मुक्ताई चरित्रं पठाम्यहम्। आगच्छत श्रवणार्थम्। अप्पा, किमपि भवता सह वक्तुम् इच्छामि। न मम इच्छा। अतीतानि 3 वर्षाणि। कति कालापर्यन्तं न वदिष्यसि? आमरणम्। किं कारणेन? सति भवतः विरोधे अपि अहं पुणेनगरे मातुलं प्रति गतवती इत्यर्थम्। सर्व प्रश्नानाम् उत्तराणि तवेव सविधे वर्तन्ते, तर्हि कथं भाषसे? वदामि अहं, यतः अहं परिवर्तनम् इच्छामि। वक्रतुण्डविषये वक्तव्यं मम। वक्रतुण्डेन सह भवतः व्यवहारः न सम्यक्। कथं न सम्यक्? भवान् तेन सह न भाषते। सर्वे न भाषन्ते तेन सह। परं तव आदेशेनैव। आवश्यकमेव। 3 वारं गणितविषये अनुत्तीर्णः भवति। कुत्र गच्छति तस्य बुद्धिः? मस्तके वर्तते वा न? माधवी, यदि मम पदे त्वं भविष्यः तर्हि कथम् आचरितं स्यात् त्वया? तत् न तथा। तर्हि कथं तत्? अप्पा, प्रमाद्यते भवता। उपरतः किं स एवम् आचरणेन मम? हा? अहं तथा नैव वदामि। तर्हि कथं? परं चिन्तयतु तस्य मानसपि। अतीतानि 3 वर्षाणि इत्थमेव चलति। तेन सह कथं व्यवहारं कर्तव्यं
यत् अहम अधिकतरम जाने. कथय मां अस्माकं कुले किम एकोपि पूर्वं गणितविषये अनुत्तीर्णः त्वम् अधिनगरम् अधिशे उत्तम गुणैः उत्तीर्यः 3-4 वर्षेभ्यः प्राक् बिट्टु अपि 10मीं कक्षायां प्रविशेत्. यूयं सर्वे प्रज्ञावन्तः. अयं दरिद्रः कथं न उत्तीर्णः भवति? न तम अस्माभिः सह तोलयतु, तस्य हानिः भवेदेते न. मा कथय तस्य हानिमुआ कल्याणमुआ. कतिपया अधिकाः शरदातीताः अस्माकं. श्वासावरोधः भवति तस्य, उन्मनी भविष्यति सः. न किमपि श्वासावरोधः. उन्नतशिरसा भ्रमति अत्र तत्र सर्वत्र ग्रामे. अतीतानि 3 वर्षाणि. परं गणितं उत्तीर्णं भविष्यति गणितं न जानीते सः. परम् आवश्यकं किं गणितस्य पारंगमनम्? आवश्यकमेव. कस्मात्? यथा शिखा मयूराणां नागानां मणयो यथा तद्वद् वेदांग शास्त्राणां गणितं मूर्धनि स्थितम्. मान्यं यत् समग्र पञ्चक्रोशमण्डले भवता तुल्यः गणिततज्ञः न प्राप्स्यते. परं तस्मात् कारणात् तेनापि ज्ञातव्यमेव गणितम् इति कः अयं दुराग्रहः? नाम किम्? पिण्डे पिण्डे मतिर्भिन्ना, कुण्डे कुण्डे नवम्पयः. जातौ जातौ नवाचारौ, नवा वाणी मुखे मुखे. सर्वेषां ज्ञाने शक्ति न समाना अस्ति. प्रत्येकस्य मतिरपि भिन्ना. यदहं प्रथमक्षणे एव जानामि वक्रतुण्डचिरेण दास्यति, तर्हि तस्य कृते किमपि न शक्यम् इति तु नास्ति. यदि स 2 वर्षापर्यन्तं न उत्तीर्ण तर्हि किम्? 2 वर्षं यावत् प्रतीक्षणीयम्. तत्र को आक्षेपः? साधु अधुना मामेव शिक्षय. मूढः अहं तस्मै दण्डितवान्. अनेनैव दण्डेन तस्य मनसि भवत्कृते अविश्वासः वैमनस्य च जायते इति जानाति वा? तर्हि किं कर्तव्यम् अस्माभिः? अद्य आगतव्यम्. इत्थमेव चलति. तेन सह कथं व्यवहारं कर्तव्यं यतः भवत्याः अधिकतरं जाने. कदाचित् एवं स्यात् तात यत् या रीतिः अवलम्ब्यते भवता तस्मै अध्यापनार्थं तया आकलनं न स्यात् तदर्थं. तर्हि किमर्थम् अपेक्षसे तथैव स शिक्षेत् इति? माधवी, तव महानगरीयं तत्त्वचिन्तनं तत्रैव अस्तु. न एतत् तत्त्वचिन्तनं तत्त्वज्ञानं वा. जानीत तावत् किं तस्य मनसि इयति एव मम प्रार्थना. पर्याप्तम्. अधुना यथा मम व्यवहारः तेन सह समीचीनमेव सः. सर्वैरपि इत्थमेव व्यवहर्तव्यम्. अप्पा मा एवं कुरुत, शृणुध्वं तावत्. माधवी, तूष्णीं भव. अपि च नेच्छामि एकमपि अक्षरम् अस्मिन् विषये. अप्पा परं कथितं नो? एकमपि अक्षरं न स्यात्. अहो अहो किम् एतत्? कस्मात् आकृष्यते तां प्रति? नाक्रोशामि तर्हि किं करोमि अहम्? इयं तव पुत्री स्वप्रज्ञां प्रतिपयति मत्पुरस्तात्. मम आचरणप्रमादान् दर्शयति. अहो शृणोति वा किमपि? मां विहाय तां कथय. महानगरं गत्वा नवे शृङ्गे सञ्जाते तस्याः. अनेन नश्येत तस्य जीवनं. शृणुत मम कथनं. तस्य न शक्यं गणितम् इति न तस्य प्रमादः. दोषपूर्णता रीतिः अवलम्ब्य पाठ्यते सः. पश्य पश्य कथम् आचरति पुत्री पिता सह. परं यद् सा वदति किम् अयुक्तिकं तत्? अधुना त्वमपि तस्याः एव पक्षे. न तथा. परं मामपि तथैव भाति. किम्? अहमेव अपराधी? वक्रतुण्डं दण्डयित्वा घोरापराधः कृतः मया.
पश्यामि ननु तस्य अवस्थां बहु मनसि गतं तस्य। न किमपि तथा लज्जातु त्यक्त्वा एव अत्र अहम् आत्मानं समर्प्य पाठयामि तं गणितं परम् उत्तीर्णः न भवति सः। कस्मात् तव दुराग्रहः स्वयं पाठनस्य? समग्र ग्रामे मत्तुल्य गणितपाठने न कोऽपि तस्मात् परं तव पाठनेन न जानाति स गणितम्। अधुना अत्रापि ममैव पीडा, अहो ममैव अपराधः। अहो जानीत तावत् किं सा प्रस्तौति? उभाभ्यां द्वाभ्यामपि किमपि कूटं रचितं पश्यामि मम विरोधे। मूढः अहम्, अज्ञः मूर्खोऽहम्। अप्पा, न मूर्खता परं तिष्ठ माधवी। भवतः अनेनैव दुराग्रहेण अनुत्तीर्णः सः गणितविषये। माधवी, अप्पा, मुक्ताई चरित्र पठति ननु भवान्? एका क्रीडा वर्तते। आगच्छत बालकः अत्र। वक्रतुण्ड, पश्य, अस्य ग्रहणः यदस्य वर्तुलस्य केन्द्रं सयं बिन्दुः यथा वृत्तपरिहे सर्वे बिन्दवः समानान्तर्याः अपि च हस्तदण्डस्य मुखात् तदन्तरं यत् त्रिज्या भवति। नैकाः त्रिज्याः कर्तुं शक्नुमः अस्य वर्तुलस्य ततश्च। अस्य वर्तुलस्य अस्य प्रस्तरस्य एका आवृत्तिर्नाम तस्य वर्तुलस्य परिधिः। तर्हि वक्रतुण्ड, कथय मां वर्तुलस्य परिधिः नाम? द्विर्पायः त्रिज्या गुणितः। समीचीनं। गणयते रे बालः परिधि। प्रथमः परिधिः, द्वितीयः परिधिः। हरि ओम नमस्ते गणपते। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि। सत्यं वच्मि अप्पा, प्रथमः परिधि। अप्पा, द्वितीयः परिधि। गणयते रे बालः परिधिः। प्रथमः परिधिः, द्वितीयः परिधिः, तृतीयः परिधिः।
तात गृह्णीत पश्य यदि रोचते वा. रुचिरम कोयश खाद्यपदार्थ. पिझ्झा भक्षयतु तात. जानामि अहं भवते रोचते. तात एकः पदार्थः अनन्यरीत्या कृत्वा अनन्यनाम्ना सिद्धः कृतः. रुचिकरो अस्ति वा. आम. तथैव तात अस्ति गृहे गृहे जीवनपरीक्षायाम् अनुत्तीर्णभूतं बालकम् अपयशस्य भयेन श्वसितुमपि न पारयति. तदिच्छति तस्य छन्दानुरोधेन अध्ययनं, तस्य परीक्षां गुणनं. यतः अस्मिन् जगति प्रत्येकं बालकम् अद्वितीयं, स्वतन्त्रं, स्वयंभू, स्वयं प्रज्ञं च आजन्मतः भवति. तस्य आत्मनः विशिष्टं स्वमतं, स्वविचारः. अधुना आवश्यकता वर्तते तस्य जन्मतः सिद्धस्य सामर्थ्यस्य परिचायिकायाः नूतनाया अध्यापनपद्धतेः.
दिशा त्रिज्या. प्रथम परिधी गणेत प्रथमः परिधिः द्वितीयः परिधिः तृतीयः परिधिः चतुर्थः